सुराणामानन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिविशृमरत्तमकण्डनतया पयोजश्रीद्वेषव्रतरततया त्वच्चरणयोः विलासः कामाक्षी प्रकटयति नैषाकरदशां स्थितिं नाकान्तीनां नखरजनुषां पादनलिन छवीनां शोणिं न तव जननि कामाक्षि नमने लभन्ते मन्दारग्रथित नवबन्धूककुसुम स्रजां सामीचीन्यं सुरपुरपुरन्ध्रीक च भराः स्फुरन्मध्ये शुद्धे नखकिरण दुग्धाब्धि पयसां वहन्नब्जं चक्रं दरमपि च लोकात्मकतया श्रितो मात्स्यं रूपं श्रयमपि दधानो निरुपमां त्रिधामा कामाक्ष्या पदनलिननामा विजयते नखश्रीसन्नद्धस्तबक निचितस्वैश्च किरणैः पिशङ्गैः कामाक्षी प्रकटितलसत्पल्लवरुचिः सदाङ्गम्यः शङ्के सकलफलदाता सुरतरुः त्वदीयपादोऽयं तुहिनगिरिराजन्यतनये वषट्कुर्वन्माञ्जीरजकलकलैर्कन्मलहरी अविंशो प्रोदण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षी स्फुटमहसि जोहोति सुधेयां मनोवेद्यां मातस्तव चरणयज्वा गिरिसुते महामन्त्रं किञ्चित् मणिकटकनाधे मृदु जपन् क्षिपन्तिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचिं पादोऽयं प्रकटयति ते मान्त्रिकदशाम्। उदिते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं नखरुचिपटेन अङ्घ्रियुगळी पुरन्ध्रीते मातः स्वयमभिसरत्येव हृदयं दिनारम्भः सम्पन्नलिनविपिनाना अभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पादस्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रथनपटु कामाक्षि पदवीं पदं ते पादङ्गीं परिकलयते पर्वतसुते शनैस्थित्वा मोहां बुद्धिम् अतः समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणिम झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमथन सीमन्तिनि जनाः प्रचण्डार्तिक्षोभः प्रमथनकृते प्रातिभसरित् प्रवाहप्रोदण्डीकरणजलदाय प्रणमतां प्रथिपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादोन्मुख्याय स्पृहयति जनोऽयं जननिते मरुद्भिः संसेव्य सततमपि चाञ्चल्यरहिता सदारुण्यै यान्ति परिणतिदरिद्राणसुषमा गुणोत्कर्षान्माञ्जीरजकळकळैर्तर्जनपटुः प्रवाळं कामाक्ष्याः परिहसति पादाब्जयुगळी जगद्रक्षा जलजरुचि शिक्षापटुतरा समैर्नम्या रम्या सततमभिगम्या बुधजनैः त्वयि लीलालोला श्रुतिषु सुरपालादिमुकुटी तटीसीमा धामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परिद्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैः स्मेरौ सारौ निगमवचसां खण्डितभव ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्कैयतपि कलयन् यावकमयं निरस्यन् कामाक्षि प्रणमजनुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दधदपि च गच्छन् अतुलतां गिरां मार्गं पादगिरिवरसुते लङ्घयति ते।